शिवे शृङ्गाराद्रा तदितरजने कुस्सनपरा सरोषा गङ्गायां गिरिसचरिते विस्मयवती हराहिभ्यो पीता सरसिरुह सौभाग्यजननी सखीषु स्मेराते मयि जननि दृष्टिं सकरुणा गते कर्णाभ्यन्नं गरुतैव पक्ष्मानि ददति पुराम्बे दुर्चित्ता प्रसमरसविद्रावणफले इमे नेत्रे गोत्रा गणपति कुलोत्तं सकलिके तवा कर्णा कृष्टा मर्दनविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्रा त्रितयमिदमीशानदयिते पुनः स्रष्टुं देवान् गृहिणः हरिरुद्रानुपरतान् रजसत्वं बिभ्रा तमैति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपति पराधीन हृदये दयामित्रै नेत्रै अरुणधवलस्यामरुचिभिः नदस्सो नो गङ्गा तपनतनयेति ध्रुवमयम् त्रयाणां तीर्थानाम् उपनयसि संवेदमनगम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधर राजन्यतनये त्वदुन्मेषा जातं जगदिदमशेषं प्रलयतः परित्रातुं संके परिवृतनिमेषा स्तव दृशः तवापन्ने कन्ने जपनयन पैशून्यचकिता निलीयन्ते तोये नियतमनिमेषा सपरिकाः इयं च श्रीबद्धा चदपुटकवाटं कुवलयम् जहाति प्रत्यूषे निशिच विघटय्य प्रविशति दृशाद्रागीयस्य दरदलितनीलोत्पलरुचा दवीयां संदीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वने वा हर्मे वा समकरनिपातो हिमकरः अरालं ते पालीयुगला मगराजन्यतनये न केशामादत्ते कुसुमशरकोदण्डकुतुकम् तिरचीनो यत्र श्रवणपदमुल्लङ्घ्य विलसन् अपाङ्गाव्यासङ्गो दिशति सरसन्दानदिशनां स्फुरद्गण्डा भोगा
प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मदरदम् यमारुह्याद्रुह्या तव निरतमर्केन्दुचरणम् महावीरो मारः प्रमदपतये सज्जितवते सरस्वत्या सूक्तिः अमृतलहरी कौसलहरी पिबन्त्या सर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारस्नागा चलितशिरसः कुण्डलगणो जनस्कारैस्तारैः प्रतिवचनमाचष्ट इव ते